अथ षोडशः सर्गः। वसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्व्यापाये हेमन्तऋतुरिष्टः प्रवर्तत। स कदाचित् प्रभातायां सर्वर्यां रघुनन्दनः प्रययावाभिषेकार्थं रम्यां गोदावरीं नदीम्। प्रह्वकलशहस्तस्थं सीतया सह वीर्यवान् पृष्ठतो नु व्रजन् भ्राता सौमित्रिरिदमब्रवीत्। अयं सकालः सम्प्राप्तः प्रियो यस्ते प्रियं वद अलङ्कृत इवा भाति येन संवत्सरः शुभः। निहारपुरुषो लोकः पृथिवी सस्यशालिनी जलान्यनुपभोग्यानि सुखभोग्य हव्यवाहनः। नवाग्रयणपूजाभिरभ्यच्च पितृदेवताः कृताग्रयणकाः काले सन्तो विगतकल्मषाः। प्राज्यकामा जनपदाः सम्पन्नतरघोरसाः विचरन्ति महीपाला यत्रास्ता विजिगीषवः। सेवमाने दृढं सूर्ये दिशमन्तकसेवितां विहीनतिलकी वस्त्रीनोत्तरादिक् प्रकाशते। प्रकृत्या हिमकोशाढ्यो दूरसूर्यश्च साम्प्रतं यथार्थनामासु व्यक्तं किमवान् गिरिः। अत्यन्तसुखसञ्चार मध्याग्निस्पर्शतः सुखाः दिवसाः सुभगादित्याश्चायास सलिलदुर्भगाः। मृदुसूर्याः सनीहाराः पटुसीताः सुरासमारुताः शून्यारण्याखिमध्वस्ता दिवसा भान्ति साम्प्रतं। निवृत्ताकाशशयनाः पुष्यनीता हिमारुणाः सीता वृद्धतरायामास्त्रियामा यान्ति साम्प्रतं। रविसङ्क्रान्तसौभाग्यस्तुषारारुणमण्डलः निःश्वासान्त इवादर्शश्चन्द्रमानः प्रकाशते। ज्योत्स्ना तुषारमलिना पौर्णमास्यां न राजते सीतेव च तपस्यामा लक्ष्यते न तु शोभते। प्रकृत्या शीतलस्पर्शो हिमविद्धश्च साम्प्रतं प्रभाति पश्चिमो वायुकाले द्विगुणशीतलः। बाष्पश्चन्नान्यरण्यानि यवगोधूमवन्ति च शोभन्तेऽभ्युदिते सूर्येण दद्विक्रोञ्च सारसैः। खर्जूरपुष्पाकृतिभिः स्थिरोभिः पूर्णतण्डुलैः शोभन्ते किञ्चिदानम्राकशालयः कनकप्रभाः। मयूखैरुपसर्पद्भिः मणिहारसंवृतैः दूरमभ्युदितः सूर्यस्य शाङ्क इव लक्ष्यते। अग्राह्यवीर्यः पूर्वाग्निमध्याग्ने स्पर्शतः सुखः संरक्तः किञ्चिदापाण्डुरातपः शोभतीक्षितौ। अवस्याय निपातेन किञ्चित् प्रक्लिन्न साध्वला वनानां शोभती भूमिर्निविष्टतरुणातपा। स्पृशंस्तु विमलं शीतमुदकं द्विरदः सुखम् अत्यन्ततृषितो वन्यः प्रतिसंकारते करम्। एते हि समुपासीना विहगाचलचारिणः नावगाहन्ति सलिलमप्रगल्भा इवाहवम्। अवस्यायतमो नद्धा निहारतमसावृताः प्रक्षुब्धा इव लक्ष्यन्ते विपुष्पावनराजयः। बाष्पसञ्चन्नसलिला ऋतविघ्नेयसारसाः किमार्द्रवालुकैस्तीरैः
सरितो भान्ति साम्प्रतं तुषारपतनाश्चैव मृदुत्वात् भास्करस्य च शैत्यादगाधस्तमपि प्रायेण रसवच्चलम् जराजर्जदितैः पद्मैः शीर्षकेसरकर्णिकैः नालशेषैर्हरिमध्यस्नैर्न भान्ति कमलाकराः अस्मिंस्तु पुरुषव्याघ्रकाली दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतपुरी त्यक्त्वा राज्यं च मानं च भोगांश्च विविधान् बहून् तपस्वी नियताहार सेते सीते महीतले सोऽपि मेलामिमां नूनमभिषेकार्थमुच्यतः वृतक् प्रकृतिभिर्नित्यं प्रयाति सरयूं नदीम् अत्यन्तसुखसंवृद्धः सुकुमारः सुखोचितः कथं द्वपररात्रिषु सरयूयवगाहते पद्मपत्रीक्षणो वीरस्यामो निरुदरो महान् धर्मज्ञः सत्यवादी च क्रीनिषेधो जितेन्द्रियः प्रियाभिभाषी मधुरो दीर्घबाहुररिन्दमः सन्त्यज्य विविधान् भोगानार्यं सर्वात्मनाश्रितः जितस्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्तमपि तापस्ये यस्त्वामनुविधीयते न प्रीत्र्यमनुवर्तन्ते मातृकं द्विपदा इति ख्यातो लोकप्रवादोऽयं भरतेनान्यथा कृतः भर्ता दशरथो यस्य साधुश्च भरतस्तुतः कथं नु साम्बा कैकेयी तादृशी क्रूरशीलिनी इत्येवं लक्ष्मणी वाक्यं स्नेहात् ब्रुवति धार्मिके परिवादं जनन्यास्तमसखान् राघवो ब्रवीतु न तीं भावत्यमाता तगर्हितव्या कथं जना तामेवेक्ष्वाकुनाथस्य भरतस्य कथां कुरु निश्चितापि किमे बुद्धिर्वनवासे दृढव्रता भरतस्नेहा सन्तप्ता बालिसी क्रियते पुनः संस्मराम्यस्य वाक्यानि प्रियाणि मधुराणि च कृत्यान्यमृतकल्पानि मनः प्रह्लादनानि च कदान्वहं समेष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवं विलपन्त्यस्त्र प्राप्य गोदावरीं नदीं चक्रेऽभिषेकं काकुत्स्थसानुजस्तः सीतया तर्पयित्वाथ सलिलैस्ते पितॄन् दैवतानि च स्तुवन्ति स्मोदितं सूर्यं देवताश्च समाहिताः कृताभिषेकः सरराजरामः सीता द्वितीयः सह लक्ष्मणेन कृताभिषेको गिरिराजपुत्र्या रुद्रः स नन्दी भगवानिवेशः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 16 सर्गः।